भगवते वासुदेवाय। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। जन्मादस्य यदोन्वदातिरतरचार्थेष्वभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृदां यदा विनिमयो यत्र त्रिसर्गो मृषा धाम्ने स्वेन सदा निरस्तकुहगं सत्यं वरं धीमहि। धर्मप्रोञ्चितकैतवोऽत्र परमो निर्मत्सराणां सदा वेद्यं वास्तवमत्र वस्तु शिवदं तावत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिस्तक्षणात्। निगमकल्पतरोर्गलितं फलं शुकमुखादामृतद्रवसंयुधं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरककादर आजुहाव पुत्रेदि तन्मयतया तरवोऽभिनेदु तं सर्वभूतहृदयं मुनिमानतोऽस्मि। यस्वानुभावमखिलश्रुतिसारमेघम् अध्यात्मदीपमधितीर्षदां तमोन्दं संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुं मुनीनां। मूगं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। यं ब्रह्मा वरुणेन्द्ररुद्रमरुदः तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः। ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुःसुरासुरगणा देवाय तस्मै नमः। कोमलं कूजयन् वेणुं श्यामलोऽयं कुमारकः वेदवेद्यं परं ब्रह्म भासताम् पुरदो मम। भूतैर्महद्भिर्या इमा पुरो विभुर्निर्माय शेते यदुमूषय पुरुष भुङ्क्ते गुणान् षोडश षोडशात्मकः सोऽलङ्कृष्ट भगवान् वचासि मे। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तावत्रय विनाशाय श्रीकृष्णाय वयं नुमः। श्रीहरे नमः श्रीहरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। अथ नवमोऽध्यायः। ब्रह्मोवाच ज्ञातोऽसि मेद्य शुचिरन्ननुदेहभाजां न ज्ञायते भगवतो गतिरित्यवद्यं नान्यत्वदस्ति भगवन्नपि तन्न शुद्धं मायागुणं व्यधिकराद्यदुरुर्विभासि। रूपं यदे तव बोधरसोदयेन शश्वन्निवृत्ततमसः सदनुग्रहाय आदौ गृहीतम् अवतार सदैकबीजं यन्नाभि पद्मभवनादकमाविरासम् नादः परं परमयद्भवतः स्वरूपम् आनन्दमात्रमविकल्पविद विद्धवर्चः पश्यामि विश्वसृजमेकमविश्वदात्मन् भूतेन्द्रियात्मकमदस्तमुपाश्रितोऽस्मि। तद्वा इदं भुवनमङ्गलमङ्गलाय ध्याने स्मनो दर्शितं त उपासकानां तस्मै नमो भगवतेऽनुविधेम तुभ्यं यो नादृदो नगरभास्विरसत्प्रसङ्गैः ये दूत्वदीयचरणाम्बुजकोशगन्धं जिघ्रन्ति श्रुतिवातनीतं भक्त्या गृहीतचरणपरया च तेषां नापैशिनाथ हृदयाम्बुरुहात् स्वपुंसाम् तावद्भयं द्रविणगेह सुहृन्निमित्तं शोकस्पृहा परिभवो विपुलश्च लोभः तावन्ममेत्य सदविग्रह आर्तिमूलं यावन्न तेऽन्त्रिमभयं प्रवृणदत् लोकः। दैवेन ते हदधियो भवदप्रसङ्गात् सर्वाशुभोपशमनाद्विमुखेन्द्रियाये कुर्वन्ति कामसुखलेशलवायदीना लोभाभिभूतमनसो कुशलानि शाश्वत् क्षुत्कृत्रिधातुभिरिमा मुहुरर्ध्यमानाः शीतोष्णवातवर्षैरतते तथा च
कामाग्निनाच्युतरुषा च सुदुर्भरेण सम्पश्यतो मन उरुक्रमसीदते मे यावत् पृथक्त्वमिदमात्मन इन्द्रियार्थम् आयाबलं भगवतो जन ईश पश्येत् तावन्न संसृतिरस्य प्रतिसङ्क्रमेद व्यत्तापि दुःखनिबकं वहति क्रियार्था अज्ञानृपातकरणा निशि निश्चयाना नानामनोरथधिया क्षणभग्ननिद्राका दैवाहतार्थरजना ऋषयोऽपि देव युष्मत्प्रसङ्गविमुखा इह संसरन्ति त्वं भावयोगपरिभावितसृतजरोज आसे श्रुतेशितपदो ननुनाद पुंसां यद्यद्धियात उरुगाय विभावयन्ति तद्दद्वभू प्रणयसे सदनुग्रहाय नादि प्रसीदति तदोपचितोपचारै आराधितः सुरगणैः हृदि बद्धकामैः यत्सर्वभूतभयदया सकलभ्ययैको नानाजनेष्वहितः सुहृदन्तरात्मा पुंसामतो विविधकर्मभिरद्वराद्यैर्दानेन चोग्रतपसा व्रतचर्यया च आराधनं भगवतस्तव सत्क्रियार्थो धर्मोऽर्पितकर्हि चिद्रियतेन यत्र शश्वत्स्वरूपमहसैव निपीतभेद मोकाय बोधदिशनाय नमः परस्मै विश्वोद्भवस्थितिलयेषु निमित्तलीला आसायते नम इदं चक्रमेश्वराय यस्यावतार गुणकर्म विडम्बनानि नामानि येषु विगमे विवशा गृह्णन्ति तेनैकजन्म सफलं शमलं सहसैव हित्वा संयान्त्यप्रावृतमृतं तमजं प्रपदे यो वाहं च गिरिशश्च विभुस्वयं च स्थिर्युद्भव प्रलय हेतव आत्ममूलं भित्वा त्रिपाद्ववृद्ध एक उरुप्रहोर तस्मै नमो भगवते भुवनद्रुमाय लोको विकर्म निरतः कुशले प्रमत्तकं कर्मण्ययं त्वदुदिते भवदर्चने स्वे यस्तावदस्य बलवानिह जीविताशां सद्यच्चिनत्य निमिषाय नमोऽस्तु तस्मै यस्माद्बिभेम्यहमहि द्विपरार्थधिष्णा अध्यासितः सकललोक नमस्कृतं यत् ते बेतभो बहुसभो वरुरत्समान तस्मै नमो भगवते दिमखाय तुभ्यं तिर्यं मनुष्य विबुधादिषु जीवयोनि स्वात्मेच्छयात्मकृतसेतु परीप्सयापगः रेमे निरस्तरधिरप्यवरुद्धदेह तस्मै नमो भगवते पुरुषोत्तमाय यो विद्ययानुपगतोऽपि दशार्धवृत्त्या निद्रामुवाक जडरीकृतलोकयात्रक अन्तर्जले हिकशिपुस्पर्शलुकूलां भीमो विमालिनि जनन्स्य सुखं विवृण्वन् यन्नाभिपद्मभवनादकमासमीड्य लोकत्रयोपकरणो यदनुग्रहेण तस्मै नमस्त उदरस्तभवाय योग निद्रावसान विकसन्नलिने क्षणाय सोऽयं समस्त जगदां सुहृदेक आत्मां सत्त्वेन यन्मृडयते भगवान् भगेन तेनैव मे धृतमनुस्मृतशदाद्यताहं स्रक्ष्यामि पूर्वदतिदं प्रणतप्रियोऽसौ एष प्रपन्नवरदो रमयात्मशक्त्या यद्यत्करिष्यति गृहीतः गुणावतारक तस्मिन् स्वविक्रममिदं सृजतोऽपि चेदो युञ्जीत कर्मशमलं च यदा विजह्यां नाभिहृदाधिगतोऽस्मि यस्य पुंसा विज्ञानशक्तिरकस्मासमनन्दशक्तेः रूपं विचित्रमिदमस्य विवृण्वदो मे मारीरिशिष्टशिशमस्य निरां विसर्गः सोऽसावदभ्रकरुणा भगवान् विवृद्ध प्रेमस्मितेन नयना बुरुहं विजृम्भन् उद्धाय विश्वविजाय च नो विषादं माद्यागिरापनयात् पुरुषः पुराणः मैत्रेय उवाच स्वसम्भवं निशाम्यैवं तपो विद्यासमाधिभिः यावन्मनोवजस्तुत्वा विरराम सखिन्नवत् अदाभिप्रेतमन्वीक्ष्य ब्रह्मणो मधुसूदनः विषण्णचेतसं तेन कल्पव्यधिकराम्बसां लोकसंस्थानविज्ञान आत्मनः परिखिद्यतः तमाहागाददाव्याज कश्मलं शमयन्निव श्रीभगवानुवाच मा वेदगर्भगास्तन्त्रीं सर्ग उद्युम्ममावह तन्मया पादिदं हृद्गे यन्मां प्रार्थयते भवान्
भूयस्त्वं तव आतिष्ठ विद्यां चैव मदाश्रयां ताभ्यामन्तर्हृदि ब्रह्मन् लोकान् द्रक्ष्यस्य पावृतान् तद आत्मनि लोके च भक्तियुक्तसमाहितः द्रष्टासि मां तदं ब्रह्मन् मयि लोकांस्त्वमात्मनः यदा तु सर्वभूतेषु दारुष्वग्निमिव स्थितं प्रदिच्चक्षीद मां लोको जह्यातर्ह्येव कश्मलम् यदा रहितमात्मानं भूतेन्द्रियगुणाशयैः स्वरूपेण मयोपेदं पश्यन् स्वाराज्यमुत्सृच्छति नानाकर्मविधानेन प्रजा बह्वीः सृक्षतः नात्मावसीदत्यस्मिन्निस्ते वर्षीयान् मदनुग्रहः ऋषिमाद्यं न बध्नाति पापीयां स्वां रजो गुणः यन्मनोमयि निर्बद्धं प्रजा संसृजतोऽपि ते ज्ञातोऽहं भवदा त्वद्य दुर्विज्ञेयोऽपि देहिनां यन्मां त्वं मन्यसे युक्तं भूतेन्द्रियगुणात्मभिः तुभ्यं मद्विचिकित्सायाम् आत्मा मे दर्शितो बहिः नाळेन सलिले मूलं पुष्करस्य विजिन्वदः यच्च कर्ताङ्गमत्स्तोत्रं मत्कदाभ्युदयाङ्गितं यद्वा तपसि ते निष्ठा स एष मदनुग्रहः प्रीतोऽहम् अस्तु भद्रं ते लोकानां विजयेच्छया यस्तौषीर्गुणमयं निर्गुणं मानुवर्णयन् य एतेन पुमा नित्यं स्तुत्वा स्तोत्रेण मां भजेत् तस्याशु सम्प्रसीदेयं सर्वकामवरेश्वरः पूर्तेन तपसा यज्ञैः ध्यानैर्योगसमाधिनां राधं निःश्रेयसं पुंसां मत्प्रीतिस्तत्त्वमित्मदम् अहमात्मात्मनां धादः प्रेष्टसन् प्रेयसामपि अदो मयि रतिं कुर्यात् देहादिव्यत्कृते प्रियः सर्ववेदमयेनेदम् आत्मनात्मात्मात्मयोनिना प्रजासृज यथा पूर्वं याश्च मय्यनुशेरते मैत्रेय उवाच तस्मा एवं जगत्सृष्टे प्रधानपुरुषेश्वरः व्यजेदं स्वेन रूपेण कञ्जनाभस्तिरोधते इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे नवमोऽध्यायः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्द।